वंदे संस्कृत मातरम सर्वेषां स्वागतम। संस्कृत प्रेमिणः संस्कृत भारती कार्यकर्तारः संस्कृत शिक्षकाः संस्कृत पंडिताः सर्वेषां कृते कश्चन महान् अवसरः उत्तमः कार्यक्रमः आयोजितः अस्ति। कार्यक्रमस्य नाम संस्कृत महासम्मेलनम्। इदं महासम्मेलनं द्वितीयमस्ति। गतवर्षे अस्य प्रारम्भः आसीत् काचिगुडा प्रान्ते तुळजा भवन धर्मशालायाम्। अस्मिन् वर्षे अपि काचिगुडा तुळजा भवन धर्मशालायामेव इदं महासम्मेलनं भविष्यति। अस्मिन् वर्षे ये मुख्याः विशेषाः, तत्र प्रथमः विशेषः श्रीपाद श्रीवल्लभ लीलामृत महापारायणम्। तस्य लघुनाम गुरुचरित्रम् इत्यपि वक्तुं शक्यते। अस्य लीलामृतस्य रचयितारः सन्ति महामहोपाध्यायाः ब्रह्मश्री दोर्बल प्रभाकर शर्मा महाभागाः। सुपरिचिताः ते। तेषाम् एषः विशेषः ग्रन्थः अवश्यं सर्वैः तत्र आगत्य पारायणे सहभागः स्वीकर्तव्यः। तद्वारा गुरुतत्त्वावबोधः, गुरूणाम् उपासना विषये सन्देहनिवृत्तिः, तथैव गुरूणां स्वरूपं कृपा कीदृशी भवति एतत् सर्वं ज्ञातुम् एषः महान् अवकाशः। अस्य आयोजनं मार्गशीर्ष कृष्ण द्वादशी त्रयोदशी चतुर्दशी एवं दिनत्रयात्मकं। तन्नाम शुक्र शनि भानुवासरेषु दिनांकरीत्या डिसेंबर मासस्य 27, 28, 29 एवं दिनत्रयात्मकः एषः महासम्मेलन कार्यक्रमः। तत्र संस्कृत प्रेमिणां कृते आवासस्य, भोजनस्य, स्नानादीनां च उत्तमा व्यवस्था प्रकल्पिता अस्ति। तद्विषये सर्वे निश्चिन्ताः भवेयुः। कार्यक्रमाः ब्राह्मे मुहूर्ते प्रारभ्यन्ते, शयनपर्यन्तं कार्यक्रमाः चलन्ति। अनेके अंशाः कार्यक्रमे भवन्ति। येषु मुख्यः अंशः गुरुचरित्रपारायणम्। द्वितीयः मुख्यः अंशः अस्ति तत्र धर्मचिन्तनं, वेदधर्मचिन्तनं, वर्णाश्रमधर्मचिन्तनं, सर्वेषां धर्मचिन्तनं, सामान्य धर्मचिन्तनम् एवं प्रतिसत्रं धर्मचिन्तनं तत्र भविष्यति। तत्र नैके ज्येष्ठाः धर्मतत्त्वज्ञाः भागं स्वीकुर्वन्ति। तेषां मार्गदर्शनं भवति। ते अस्माकं सन्देहनिवृत्तिमपि कुर्वन्ति। तद्विषयकः कश्चन ग्रन्थः अस्मिन् मासे एव सप्ताहात् पूर्वम् आविष्कृतः।
तस्य ग्रन्थस्य आधारेण एव धर्मचिन्तनं भविष्यति। द्वितीयः अंशः वेदांगानां सम्मेलनं। तृतीयः अंशः वैदिक क्षेत्रे सर्वोच्च परीक्षा निर्वहणम्। तत्र प्रारंभोत्सवे परमपूज्याः अनन्तश्री विभूषिताः माधवानंद स्वामिनः उपस्थिताः भवन्ति। पुनः शनिवासरे अथवा भानुवासरे परमपूज्याः गोविंददेवगिरि स्वामिनः अपि आगमिष्यन्ति। येषां परिचयः अस्माकं सर्वेषाम् अयोध्या राम मंदिर निमित्तेन अस्ति। अयोध्या राम मंदिर क्षेत्रस्य ते कोषाध्यक्षाः तथैव श्रीमान नरेंद्र मोदी प्रधानमंत्री महोदयः एनं गुरुत्वेन स्वीकरोति। तेषामपि आगमनम् अस्मिन् महासम्मेलने भविष्यति। विशेषाः के इत्युक्तौ इदं महासम्मेलनम् अनेकाः उत्तमाः संस्थाः एकीभूय कुर्वन्तः सन्ति। यत्र मुख्या संस्था अस्ति श्री मल्लिनाथ सूरि विद्या परिषत्, द्वितीया संस्था अस्ति श्री पुरुषोत्तम धर्म प्रचार सभा, तृतीया संस्था अस्ति दर्शनम नाम्ना सुप्रसिद्धा आध्यात्मिक वार्ता मासपत्रिका, चतुर्थी संस्था श्री लक्ष्मी गणपति सेवा परिषत्, तत्र पंचमी संस्था अस्ति श्री विश्रा विद्या संस्था, अनंतरम संस्कृत भारती, गीता संस्कृतम, भक्ति साधनम, आंध्र गीर्वाण विद्यापीठम, एताः संस्थाः संभूय सम्मील्य इदं महासम्मेलनं सफलं करिष्यन्ति। तत्र सामाजिक धर्म प्रबोधः, संध्योपासनं, शास्त्र सम्मेलनं, नित्यस्तोत्र पारायणं, विशेष धर्म चिंतनं, साहित्य कवि सम्मेलनं, तेन सह ओगीटी पुरस्कार सभा एवं अनेके विशेषे कार्यक्रमाः भवन्ति। आगच्छन्तु, वयं सर्वे मिलित्वा इदं महासम्मेलनं सफलं संपूर्णं सर्वेषां लाभप्रदं यथा भवेत् तथा साधयेम। सर्वेभ्यः धन्यवादाः, नमस्काराः। जयतु भारतं, जयतु संस्कृतम्।